सवित्री जगदेकचिक्षुषे जगत्प्रसूतिस्थितिना सहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चिनारायण शङ्करात्मने ततो युद्धपरिश्रान्तम् समरीचिन्तया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्या द्रष्टुमभ्यागतोरणम् उपागम्या ब्रविद्रामम् अगत्स्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनम् येन सर्वानरिन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् युर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्वाविवस्वन्तं भास्करम् भुवनेश्वरम् सर्वदेवात्मको ह्येषा तेजस्वी रश्मिभावनः देवा लोकान पाति देवासुरागणन् लोकान्पातिगवस्तिभिः येश ब्रह्म च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोदनदःकालो यमः सोमो यपां पतिः पितरो वासवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्ने प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्याः सविता सूर्यः गकः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदस्वसहस्राचिः सप्तसप्तेर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वस्ता माताण्डकोंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनासनः स्तमो वेदी पारगह, गणावृष्टिरपां मित्रः विन्द्या वीते प्लवं गमः आतपी मण्डलीमृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा र तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपोविस्वभावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उक्राय वीराय सारङ्गाय नमो नमः नमः नमाह पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौत्राय वपुषे नमः तमोग्नायाहिमग्नाय शत्रुघ्नाय मितात्मने कृतज्ञाग्नाय देवाय ज्योतिषाम्पदये नमः तप्तचामेकराभाय वह्नये विश्वकर्मणे समस्तमोऽभिनिज्ञाय रवये लोकसाक्षिणे नाशयत्येष वैभूतम् तदेव सृजति प्रभुः पायत्येषा तपत्येषा वर्षत्येषा गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव फलमेव च यानि कृत्यानि लोकेषु सर्वविः प्रभुः येन मापस्सुकृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रः देवदेवं जगत्पतिं ये तत् जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणम् त्वं वदिष्यसि एवमुक्त्वा तदागच्छो जगमाचार्यतागतम् एतच्छ्रुत्वा महातेजः नष्टशोको भवत्तदा दारयामास सुप्रीतः घवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जत्वा तु परं हर्षमवाप्तवान् त्रिराचम्या शुचिर्भूत्वा वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदेतस्या अत अथ रविरवदनिरीक्ष रामम् मुदितमनाः परमम् प्रशिष्यमाणः निशि संक्षयम् विदित्वा सुरगणमद्य गतो